देवीं सर्वकामार्थसिद्धये पौत्रधनं धान्यं हस्तश्वाजाभिडोरथम् प्रजानां भवसि माता आयुष्मन्दं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरी चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते सोमं विभतो वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी सर्वं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा देवी भावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मफलायताक्षी प्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पद्मासनस्था विपुलकटितटी पद्मपत्रागताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षरब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कुशौ भाषमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां कोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात् वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वाममुष्वः उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीः
सावीरस्मभ्यमस्मभ्यगुं सावी अस्मभ्यमित्यस्माभ्यम् सावीरिति सावी वामस्य वामस्य क्षयस्य वामस्य वामस्य क्षयस्य क्षयस्य हि क्षयस्य देवदेव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरयाया भूरेर्देव देव भूरेरया भूरेरयाया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया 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 या धिया वामभाजो वामभाजो धिया या धिया वामभाजः वामभाजो वामभाजो धिया धिया वामभाजस्यामस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजस्यामस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः यामेति स्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि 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 नुगन्नुगं वीर्याणि प्रप्रवीर्याणि नुगन्नुगं वीर्याणि वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रप्रवोचं यो वोचं प्रप्रवोचं यः यो वोचं वोचं यः पार्थिवानि पार्थिवानि यो वोचं वोचं यः पार्थिवानि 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 यो यः पार्थिवानि विभमे विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विभमे विभमे रजागुंसि यो रजागुंसि विभमे विभमे रजागुंसि यः मम इति ममे रजागुंसि यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्तगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः उत्तरमित्युत्तरम् सधस्थं विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगाय स्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटं विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः विष्णोरराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णोर्विष्णोरराटम्
विष्णोरराटमसि रराटमस्यसि रराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोर्विष्णोरस्यसि विष्णो पृष्ठं पृष्ठं विष्णोरस्यसि विष्णो पृष्ठं विष्णो पृष्ठं पृष्ठं विष्णोर्विष्णो पृष्ठमस्यसि पृष्ठं विष्णो पृष्ठमसि पृष्ठमस्यसि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णो विष्णोर्विष्णोरस्यसि विष्णोश्न्यत्रे श्न्यत्रे विष्णोरस्यसि विष्णोश्न्यत्रे विष्णोश्न्यत्रे श्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णोस्थश्न्यत्रे श्न्यत्रे स्थो विष्णो विष्णोर्विष्णोस्थस्थो विष्णो स्योर्विष्णोस्थस्थो विष्णो स्योर्विष्णोर्विष्णोस्योरस्यसि स्योर्विष्णोर्विष्णोस्योरसि स्योरस्यसि स्योरसि विष्णोर्विष्णोरसि स्योरसि विष्णो विष्णोर्विष्णोरस्यसि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्यसि विष्णोर्ध्रुवं विष्णोर्ध्रुवं ध्रुवं विष्णोर्विष्णोर्ध्रुवमस्यसि ध्रुवं विष्णोर्विष्णोर्ध्रुवमसि ध्रुवमस्यसि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमसि ध्रुवं ध्रुवमसि असि वैष्णवं वैष्णवमस्यसि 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 वैष्णवमसि वैष्णवमस्यसि वैष्णवं वैष्णवमसि विष्णवे विष्णवेसि वैष्णवं वैष्णवमसि विष्णवे विष्णवेस्यसि विष्णवे त्वा विष्णवेस्यसि विष्णवे त्वा विष्णवे विष्णवे कर्मणे कर्मणे वां देवेभ्यो देवेभ्यो वां कर्मणे कर्मणे वां देवेभ्यः देवेभ्यो देवेभ्यो वां देवेभ्यः सकेयगुं सकेयं देवेभ्यो वां देवेभ्यः सकेयं देवेभ्यः सकेयगुं सकेयं देवेभ्यो देवेभ्यः सकेयं वेशाय वेशाय सकेयं देवेभ्यो देवेभ्यः सकेयं वेशाय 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 सकेयगुं सकेयं वेशाय वेशाय सकेयगुं यं वेशाय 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 प्रत्युष्टं प्रत्युष्टं वेशाय वेशाय प्रत्युष्टं प्रत्युष्टं प्रत्युष्टगो रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टगुं रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टा प्रत्युष्टा रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टाः प्रत्युष्टमिति प्रति उष्टम् रक्ष प्रत्युष्टा प्रत्युष्टा रक्ष रक्ष प्रत्युष्टा अरातयो रातयः प्रत्युष्टा रक्ष रक्ष प्रत्युष्टा अरातयः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा प्रत्युष्टा अरातयो धूर्धूररातयः प्रत्युष्टा प्रत्युष्टा अरातयो प्रत्युष्टा इति प्रति उष्टाः धोरस्यसि धोरसि धोर्वधोर्वासि धोरसि धोर्वधोर्वास्यसि धोर्वधोर्वन्तं धोर्वन्तं धोर्वास्यसि धोर्वधोर्वन्तं धोर्वधोर्वन्तं धोर्वन्तं धोर्वधोर्वधोर्वन्तं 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 धोर्
बतन्धोर्बधोर्बतयो यस्तन्धोर्बधोर्बतयः तयो यस्तन्तयोस्मानस्मान् यस्तन्तयोस्मान् योऽस्मानस्मान् योऽस्मान् धोर्वतिधोर्वत्यस्मान् योऽस्मान् धोर्वति यस्मानस्मान् धोर्वदितन्तन्धोर्वद्यस्मानस्मान् धोर्वदितन्तन्धोर्वतिधोर्वतितन्धोर्वतिधोर्वतितन्धोर्वा धोर्वयं वयं वयं यं वयं वयं वयन्धोर्वामो धोर्वामो वयं वयन्धोर्वामः वयं धोर्वामस्त्वन्धोर्वामो वयं धोर्वामस्त्वं धोर्वामस्त्वन्धोर्वामो धोर्वामस्त्वन् देवानां त्वन्धोर्वामो धोर्वामस्त्वन् देवानामस्यसि देवानामसि चक्षुषा प्रेक्षेमाभिर्मा संविद्धामात्वा हि गुंसि अधिप एव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीनिवासः परदैवतन्नः श्रीनिवासः परबन्धनन्नः श्रीनिवासः कुलदैवतन्नः श्रीनिवासः परमगतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयि तु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रियः कान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय